ఓం భజత్రీలు గట్టి వేళ
आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति योपामायतनं वेद पद्यं योपा अपामायतनं पद्यन्यस्यायतनं वेद आपो वै पद्यन्यस्यायतनं य एवं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति योऽप्सुनामं प्रतिष्ठितां वेद राजाधिराजाय वृणज्ञराहिणे कामान् कामकामाय मह्यो कुबेराय वै श्रवणाय ॐ तद्ब्रह्मा ॐ तदात्मा ॐ तत्सर्वम् अन्तर्जगद्भूतेषु गुहायां विश्वमूर्तिषु तत्पुरुषाय विद्महे महादेवाय धीमहि कात्यायनाय विद्महे कन्याकुमारी धीमहि दाशरथाय विद्महे सीतावल्लभाय धीमहि महादेव्यै च विद्महे श्रीरामभद्रे च धीमहि आञ्जनेयाय विद्महे वायुपुत्राय धीमहि वज्रनखाय विद्महे तीक्ष्णकृष्णाय धीमहि सर्वे भक्तानां सह कुटुम्बानां सपुत्रपुत्रिकावर्गाणां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुष्य आरोग्य ऐश्वर्य उद्योग व्यापार व्यवहार व्यवसाय राजगृहे राजमुखे सर्वदा श्री बाला त्रिपुर सुंदरी देवता महालक्ष्मी महाकाली महासरस्वती पार्वती देवताये कलशे सुवर्ण दिव्य मंत्र पुष्पं पुष्पाలు కలసమే వేసేటప్ప సమర్పయామి పుష్పాలు పట్టుకున్న వాళ్ళు ఆలయ కమిటీ మెంబర్స్ మాత్రం ఆ కలశం మీద వేసి నమస్కారం చేసుకొని ఎక్కడ వారక్కడ 3 ప్రదక్షిణాలు చేయండి यानि कार्य बाबा निजनवान् करगुणानि च तानि तानि नमस्ते विलक्षणं पदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः कृपया देवाशरणागतवत्सल अन्यदाशरणन्नास्ति त्वमेव शरणं मम अस्मात् कारुण्यभावेन रक्ष रक्षो श्री बाला त्रिपुरसुन्दरी देवतायै साष्टाङ्गनमस्ते